ओम नमो वर्णमावाहयामि ओम यमाय शोभकं सुरदाय यमाय धूताविः यमकं यज्ञोगत्रडिदोतो रङ्कुतः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्ति शान्ति शान्तिः पूर्वाकर्ण्यस्तेन अर्घ्यं परिकल्पयामि पाद्यं परिकल्पयामि आचमनं परिकल्पयामि स्नानं परिकल्पयामि ओम श्रीवरावृणीमहे गातुं विज्ञाय गातुं विज्ञपतये देवे स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुमेषयन् सन्नोऽस्तुद्विपदे सञ्जनिष्पदे ओम शान्ति शान्ति शान्तिः जन धूपमाग्रापयामि प्रत्यक्ष दीपारात्मं समर्पयामि वनस्पतिविरणाग्ने सुचितमाग्रेश्वर देवानां धूपोऽयं प्रतिकुशतां नैवेद्यं ओम भूर्भुवस्वः नैवेद्यं समर्पयामि ताम्बूलं समर्पयामि सुवर्णमन्त्रपुष्पदर्शनां समर्पयामि अक्षत्रं आत्मनमस्कारां समर्पयामि देवताय नमः कलशवर्णाय नमः जनावहनादि षोडशोपचारेण अर्घ्यं परिकल्पयामि पाद्यं परिकल्पयामि आचमनं परिकल्पयामि स्नानं शैवरावृणीमहे गातुं विज्ञाय गातुं विज्ञपतये दैवे सुस्थिरस्तुनः स्वस्तिर्मानुषेभ्यः ओम गन्धिनाथदेशजं सन्न्यास्तु द्विपदे सञ्जतिष्पदे ओम शान्ति शान्ति शान्तिः धोदका फलोदका स्नानं समर्पयामि प्रणामदर्शुद्धमुखे आचमनं समर्पयामि वस्त्रार्थं प्रकरणार्थम् आवरणार्थं यज्ञोपवीतार्थम् अक्षतां समर्पयामि श्री चन्दनं समर्पयामि चन्द्रादिपुष्पादिकं समर्पयामि पुष्पैः पूजयामि मानवलिकामाला पुष्पैः पूजयामि धूपं दीपाराधनं समर्पयामि नैवेद्यम् ओम भूर्भुवस्वः फलं निवेदयामि प्रचिंतयामि वर्णदीपालदेवताय नमः वर्णकला चन्द्रेन्द्रो बृहस्पतिः चन्द्रो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि व्रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतमाम् अवतभक्तारम् ओम शान्ति शान्ति शान्तिः फलं निवेदयामि ओम भूर्भुवस्वः పుణ్యవాహనాది శుభోపచార పూజాం సమర్పయామి అక్షంతలేసి నమస్కారం చేసుకొని ఆ మూలకి వెళ్ళండి ఇక్కడ రండి అగ్నిదిగ్భాగే అగ్నిదిక్పాలక దేవతాయ నమః कलशवर्णाय नमः पूर्वाचार्यहस्तेन अर्घ्यं परिकल्पयामि वनानि त्रये इमे लोकाः रुद्यामेव तद्वीर्या येषु लोकेषु प्रतिष्ठति अर्घ्यपाध्याचमनं करिष्ये स्नानवस्त्रधूपदीपादि सर्वोपचारां समर्पयामि धूपम् ओम धूर्वसि धूर्वधूर्वन्तं धूर्वतं योऽस्मा धूर्वते तं धूर्वयं वयं धूर्वमस्तं देवानामसि उद्दीप्यस्य जातवेदोपग्नं निर्वृतिं मम पशुगुष्यमश्यमावः जीवनं च दिशो दिशः धूपमाग्रापयामि नैवेद्यं ओम भूर्भुवस्वः देवसत्यासुविद प्रशवे अश्विनोर्बाहुभ्यां भूष्णोस्ताभ्यां माददे नैवेद्यं अक्षंतरेण ध्यानवाहनादि षोडशोपचार पूजां समर्पयामि अग्निदिक्पालक देवता अनुग्रह प्रसाद सिद्धिरस्तु మా కూర్చొని టైం పడుతుంది 1 అవర్ పడుతుంది 108 కలశాలతో రాసదే దీర్ఘమాయుః సవితా పశ్చా సవితా పురస్తాత్ సవితోద్ధారాత్ సవితా ధారాదత్తాత్ సవితానః సుమతు సర్వదా దిం సవితానో రాసదాం దీర్ఘమాయుః భద్రం కర్ణేః శృణుయామ దేవాః భద్రం పశ్యేమాక్షవిర్యజత్రాః శ్రీరంగైః పుష్పవాగం స్వస్తినోభిః విషయమదేవహితాయుః స్వస్తిన ఇంద్రో వృత్రశ్రవాః స్వస్తిన పూషా విశ్వవేదాః స్వస్తినస్తార్క్ష్యోరిష్టనేమి స్వస్తినో बृहस्पति धातु नैवेद्यम् ओम भूर्भुवस्वः सपरिवाराश्रिते श्री नैर्ति कलशवर्णाय नमः ज्ञानवाहनादि षोडशोपचार पूजां समर्पयामि नमस्कारं कुर्यात्। तदङ्गत्वना वायुदिग्भागे अग्निदिक्पालक देवताय नमः कर्णशवर्णाय नमः पूर्वाचार्यहस्तेन अर्घ्यं परिकल्पयामि नैवेद्यम् ओम भूर्भुवस्वः सपरिवाराश्रिते श्री नैर्ति कलशवर्णाय नमः ज्ञानवाहनादि षोडशोपचार पूजां समर्पयामि नमस्कारं कुर्यात्। तदङ्गत्वना वायुदिग्भागे
कलशवर्णाय नमः। ओम तव वायुतस्पते सच्युत्थामाधरद्वताम् अवांस्यां वृणीमहे। वायुकलशवर्णमावाहयामि स्थापयामि स्थापयामि तत्त्वसिंहासनं समर्पयामि। अर्घ्यं पाद्यं आचमनं परिकल्पयामि स्नानं परिकल्पयामि। नमो ब्रह्मणे नमो स्वग्ने नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पते नमो विष्णवे बृहते करोमि सन्त्वासिञ्चामि यजुषा प्रजामा युद्धनं च नैवेद्यं स्नानवस्त्रधूपदीपादि सर्वोपचारान् समर्पयामि। ओम भूर्भुवस्वः देवसत्यास्मृतिप्रसवे अश्विनोर्बाहुभ्यां उष्णोस्ताभ्यां माधते। ओम भूर्भुवस्वः तच्चवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सच्चित्तवर्तेन परिहृज्यामि अमृतो वस्त्रनोसिः। ओम भूर्भुवस्वः ओम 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 सपरिवाराश्रिते श्री वायुकलशवर्णादेवताय नमः। ध्यानवाहनादि षोडशोपचार पूजां समर्पयामि। नमस्कारं कुर्यात्। ईशानदिग्भागे ईशानकलशवर्णाय नमः। गन्धं परिकल्पयामि पुष्पं परिकल्पयामि धूपं परिकल्पयामि दीपं परिकल्पयामि। उद्दीप्यस्य जातवेदो पक्नं निर्ऋतिमम पशुगुष्यमश्यमावः जीवनं च दिशो दिशः। धुर्वसि धुर्वधुर्वन्तं धुर्वतं योऽस्माद्धुर्वते तं धुर्वयं वयं धुर्वम् अस्तं देवानामसि। धूपमाग्रापयामि प्रत्यक्षा दीपाराधनं समर्पयामि। नैवेद्यं ओम भूर्भुवस्वः देवसत्यास्वितिप्रसवे अश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां माधते। नैवेद्यं समर्पयामि ताम्बूलं समर्पयामि सुवर्णमन्त्रपुष्प दक्षिणां समर्पयामि आत्मनमस्कारां समर्पयामि। हस्तेन अर्घ्यं पाद्यम् आचमनं परिकल्पयामि स्नानं परिकल्पयामि पूष्णोस्ताभ्यां माददे। मधुरिमागं समेत पश्यदा सौभाग्यमस्मै दत्तायादास्तं विपरीतना। रुद्रादि कुङ्कुमावलेपनं समर्पयामि पुष्पैः पूजयामि। हिमानमल्लिकामाल्यां तुलसीदलान् पुष्पान् निक्षिप्य पुष्पैः पूजयामि। धूपमाग्रापयामि प्रत्यक्ष दीपाराधनं समर्पयामि फलं निवेदयामि। ओम भूर्भुवस्वः ओम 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 सपरिवाराश्रिते श्रीमध्ये कलशवर्णाय नमः। ध्यानवाहनादि षोडशोपचार पूजां समर्पयामि। तदङ्गित्वेन करणि ఇక్కడ కూర్చోండి మీ ఇద్దరు అటు కూర్చోండి అటువైపు కూర్చోండి మీ ఇద్దరు ఇటు కూర్చోండి। ప్రథమే యత్ర యత్ర రఘునాథ కీర్తనం తత్ర తత్ర కుతమస్తకాంజలిం భాష్పవారి పూలు नमतराक्षिशान्तकम् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमतं समर्पयामि। वस्त्रार्थम् अलङ्करणार्थम् आभरणार्थम् यज्ञोपवीतार्थम् अक्षतां समर्पयामि। दिव्यश्री चन्दनं समर्पयामि। यादास्तं विपरीतना रुद्रादि कुङ्कुमावलेपनं समर्पयामि। अष्टोत्तर पुष्पार्चन पूजा कैंकर्यमहं करिष्ये। అందరూ కూడా ఓం ఆంజనేయాయ నమః అనుకుంటూ ఉండండి। नंबर विद्या परिहारा नंबर सौर्य विनाशका नंबर महेंद्र नाकुदेन परमेंद्र प्रभेदकान सर्वग्रह निवासन देवसेना साई कृतेन सर्वदुःखहरान सर्वलोकचारणेन मनोदवान भारजात्रमलस्थान सर्वदस्वरूपतेन विस्तरान महाकायान सर्वरोगहरान प्रभेदं बलसिद्धिकरान सर्वसंप्रदकान कमसेना नायकान भविष्यत्तुराजनान कुमार ब्रह्मचारिणे नमः। दत्तकुंडल दीप्तिदान संचलद्बाल संपन्नान शिखोज्ज्वलान गंधर्वदत्तज्ञान महाबलपराक्रमान् कारागार गर्भविमुक्त शृंखलाबन्धमोचकान् सागरोत्तकान् रामदूतान् प्रतापदेन वारणान् केसरीसुतान् सीताशोक निवारकान् अंजनागर्भसम्भूतान् बालार्कसदृश्यान् विभीषणपरिक्रान्त शीघ्रयोगुलान्तकान् लक्ष्मणप्राणधात्रेण वज्रकायान् महासुतेन् चिरञ्जीविनेन रामभक्तान् दैत्यकारविघातान् क्षत्रेण कारणाभान पंचवक्रान् महातपसिलंकणी भंजनान् श्रीमदेन सिंहिका प्राणभंजनान् गन्धमादमशिरस्यान् लंकापुरविध्वंसकान् सुग्रीवसुजवानतरान् सूरान् दैत्यकुलान्तकान् सुराच्युतेन महादेशिनेन रामचूडामणि प्रधान कामरूपिणे धीमेन कुस्तान् कबलीकृतमाप्ताण्डलान् विजितेन्द्रियान् रामसुग्रीवसुदात्रेण महारावणान् स्फटिकभावान् वागधीशान् वत्सलान् देवनखात्रेण सुचेन वाक्गुणेन द्रोणदान कारणेन प्रथमनान् हरिमर्कटमर्कटान्तरस्पदमोदान सर्वपदेकान् दशबाहवेन लोकपूज्यान् आदने स्वादोदाभ्यो नमः। नानाविध सुगन्धपरिणोत्र पूजां समर्पयामि।
धूपमाग्रापयां प्रत्यक्षा दीपाराधनं समर्पयामि ध्रुवति ध्रुवधूपन्तं ध्रुवतं योऽस्मात् ध्रुवति ध्रुवमस्तं देवानामसि धूपमाग्रापयामि प्रत्यक्षा दीपाराधनं समर्पयामि धूपदीपान्तरं शुद्धमुखे आचमनं समर्पयामि नैवेद्यं भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यन्तवर्तेन परिसिञ्चयामि अमृतो वस्त्रनमसिः ॐ ॐ ॐ ॐ सपरिवाराय श्रीमते श्री प्रसन्नाञ्जनेय स्वामी परब्रह्मणे नमः महाकुम्भ प्रधानकलशवर्णदेवताय नमः फलं निवेदयामि ताम्बूलं ताम्बूलं समर्पयामि सुवर्णमन्त्रपुष्प दक्षिणां समर्पयामि आत्मनमस्कारां समर्पयामि मङ्गलनीराजनम् वैशाखे मासे कृष्णायां दशम्यां मंदवासरे पूर्वाभाद्रप्रभूताय आंजनेयाय मंगलम करुणासपूर्णाय फलपुष्पव्ययाय च माणिक्यहारकण्ठाय आंजनेयाय मंगलम मंगलाशासनपरै मदाचार्य पुरोगमै सर्वैश्च पूर्वैराचार्यै सद्गुतायास्तु मंगलम् प्रधानकलशवर्णाय नमः ध्यानवाहनादि षोडशोपचार पूजां समर्पयामि बोल राजा रामचंद्र भगवान की बोल पवन सुत हनुमान की ओम ध्यानवाहनादि षोडशोपचार पूजां समर्पयामि ओम वस्त्रम् आच्छादनं ఇక్కడ వస్త్రాలు తీసుకోండి అవాద్రతమృతాన్ మిత్రాభరణ సజేదే వస్త్రం ఆచ్ఛాద్య वस्त्रम् आच्छाद्य इवं वस्त्राणि वसादे युगोर्चिन्द्रावन्दवो सर्गाः अवादृतमनृतान् मित्रावरणो सजेदे अक्षतुर् पసుపు కుంకుమ పూరే అక్కడి నుంచి పైకి కిందికి రండి षोडशोपचार पूजां समर्पयामि रुद्रादि कुंकुमावलीवनं समर्पयामि पूर्वे गन्धान् धारयामि गन्धद्वारान्ध्रादृशान् च पुष्टान् करेशनीम् ईश्वरेगं सर्वभूतानां तामिहोपह्वये श्रियम् आयनिते परायणे दर्पेर आयनिते परायणे दुर्वारोहन्तु पुष्पणे हृदाश्च पुण्डरीकाणि समुद्रस्य गृहायिमे मूడు భాగాలు చేశానికి దర్భ మూడింటి మీద పెట్టండి ఎక్కడదు दर्भकूर्चान् निक्षिप्य देव सत्यासुविध प्रसवे अश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां मादधे धूपमाग्रापयामि अगरतुलु वनस्पति वीणा अकड़े उन्नायि वनस्पति वीणा गन्धेषु संगीतम् अग्रेसरो देवानां धूपोऽयं प्रतिगुह्यतां धूपमाग्रापयामि प्रत्यक्ष दीपाराधनं समर्पयामि मूर्धानं दिवोर्तिं पृथिव्या वैश्वानरमुताजातमग्निं कविगं सम्राजा मतिञ्जनानमासन्नापात्रं जनेन्द्र देवाः धूपं दीपाराधनं समर्पयामि కొబ్బరికాయ కొట్టండి నైవేద్యం అన్నిటి చుట్టూ తిప్పేసి కొట్టు నీళ్ళు అక్కడ చెంబులో వేయండి ఓం భూర్భువస్వః చెంబులో వేయండి అలా వేయండి తచ్చ విద్రువరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ఆ పల్లెంలో పెట్టండి తచ్చ విద్రువరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ సత్యంతవర్తేన పరిశించయామి అమృతోపస్త్రనమసిః ఓం భూర్భువస్వః नैवेद्यं देव सत्यासुविध प्रसवेश्वनोर्बाहुभ्यां भूष्णोस्ताभ्यां माददे नैवेद्यं समर्पयामि ఆ చెంబులో ఉన్న నీళ్ళు జల్లి చేయి చూపించండి కొబ్బరి ముద్దయా సార్వభౌమాయ మంగళం వైశాఖి మాసి కృష్ణాయాం దశమ్యాం మందవాసరే పూర్వాభాద్ర ప్రబోధాయ ఆంజనేయాయ మంగళం మంగళాశాసన పరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం बोल राजा रामचंद्र भगवान की बोल पवन सुत हनुमान की गोविंदा ఈరోజు ఆంజనేయ స్వామి యావనపై ఆవిర్భవించినటువంటి రోజు పురాణ కాలం నుండి ఆంజనేయ స్వామి ప్రత్యేకంగా భక్తులందరి చేత పూజలు అందుకునేటువంటి పరమ పవిత్రమైనటువంటి ఈ రోజున మనమంతా కూడా ఇంద్రనగర్ ప్రాంతంలో వేయించున్నటువంటి క్షేత్రపాలక ప్రసన్నాంజనేయ స్వామివారికి దాతల సహకారంతో 108 కలశాలతో ఆ స్వామివారికి పుట్టినరోజు సందర్భంగా మనం భగవంతుడికి ఏమి ఇచ్చుకోగలం పత్రం పుష్పం ఫలం తోయం అంతకన్నా ఏమి ఇచ్చుకోలేం కదా ఆయన మనకు ఎన్నో రెట్లు ఇస్తుంటాడు దానికి ప్రతిఫలంగా మనం ఇచ్చే ఈ చిన్న కార్యక్రమంలో మనం అందరం భాగస్వాములు అవుతున్నందుకు మన జన్మ ధన్యం అవుతుంది ఆంజనేయ స్వామి మీ అందరికీ కూడా సర్వకాల సర్వ అవసరయందు ఆ ప్రసన్నాంజనేయ స్వామి రక్షగా ఉండాలని
అందరినీ స్వామిని వేడుకుంటూ ఓం ఆంజనేయాయ నమః అనే నామాన్ని జ్ఞాతం విజ్ఞపతయే దైవే స్వస్తిరస్తునః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జగాదివేషజన్ షన్నో అస్తు ద్విపదే షంచతుష్పదే ఓం శాంతి శాంతి శాంతిః. ఓం స్తే మన్యో విదద్భద్రసాయక సహ ఓజ పుష్యతి విశ్వమానుషతు ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. కర్పూరం. ఓం ఆంజనేయాయ నమః. కొబ్బరికాయ. ఓం ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. ఓం ఓం ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. ఓం ఆంజనేయాయ నమః. హరి ఓం ఉద్వాసయిష్యే. లేచి కొబ్బరికాయ చుట్టూ తిప్పేసి కొట్టేసేయండి. హరి ఓం దృష్టిదోష సకలదోష నరదోష సమస్తదోష పీడా పరిహారార్థం సమస్త మంగళాభాప్యర్థం అష్టోత్తర శతకలశాభిషేక మహోత్సవకర్మాఖ్యం శ్రవణ తిరుమంజన మహోత్సవకర్మాఖ్యం నారికేలం నిక్షిప్య. హరి ఓం ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్. హిరణ్యపాత్రం మదో పూర్ణం దధాతి మది వ్యోసానిదే కదా బ్రహ్మణుపహారతే కదైవ యజమానాయస్తేషో దధాతి. అక్షంతలే. ఓం యజ్ఞేనజ్ఞమైదంతదేవాహస్తాని ధర్మాణి ప్రథమాన్యాసందేహ నాకం మహిమానస్పదంతే తత్ర పూర్వే సాధ్యా సంతి దేవాః క్షేమాయ పునరాగమనాయ చ. స్టార్ట్. ఉన్నారు లోపల ఎవరున్నారు? నువ్వు పోతావు. బిందే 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 ఇక్కడ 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 బిందె అక్కడ పెట్టుకో. చెంబులు అట్లా చెంబులు తీసుకుపోతారా? సరే ఓకే. క్షేమాయ పునరాగమనాయ చ. క్షీరం. ఓం ఆప్యాశ సమేతతే పురుషః సహస్రాక్ష సహస్రపాత్ సభోగం విశ్వతో రుద్వా అచ్చదిష్టదశాంగులం పురుష ఏవేదకం సర్వం యద్భూతం విశ్వభవ్యం ఉదామతత్వశేషానః ఇదంతి ఏతావానస్య మహిమా అతోఛాయాగుచ్చ పురుషః ఆదోస్యేహ విశ్వభూతాని త్రిపాదస్యామృతందిభిః త్రిపాదోర్ధ్వోదయీత్ పురుషః ఆదోస్యేహ భవాత్మనః తతో విశ్వం జగ్రామదో శాసనానశనే అదః పశ్చాద్భూన్మతో పురః యత్పురుషేణ హవిషా దేవాయజ్ఞమదన్వద వసంతో గ్రీష్మ యుష్మ శరద్భవిః సప్తాస్యాసన్ పరిదయః త్రిసప్తः సమితి కృతాః దేవా యజ్ఞంతన్భానా అవగ్నన్ పురుషం వశం తం యజ్ఞం బర్హిషి ప్రోక్షన్న పురుషం జాతమగ్రతః తేన దేవా యజంత సాధ్యార్షయశ్చయే తస్మాజ్జజ్ఞాసరోదః సంవృతం వశుదాజ్యం వశోగుష్టాగుచక్రే వాయుయాన్ ఆరణ్యాన్ గ్రామ్యాశ్చయే తస్మాదజాయత తస్మాదశ్వాజావయః యత్పురుషం విదదహు తదిదావ్యకల్పయన్ ఔరోపాదాక్షేదే బ్రాహ్మణోస్య మకమాసీత్ బాహోరాజన్యకృతః ఊరూతదస్య సూర్యో అజాయత ముఖాదీంద్రస్యాగ్నిశ్చాభ్యా ఆసీదంతరిక్షం శ్రీష్ణోజ్జౌ సమవర్తత తద్భ్యాం వివిధసూత్రాత్ తదా లోకాగుం మకల్పయన్ వేదాహమేదం పురుషం మహాంతం ఆదిత్యవర్ణం తపసస్వపారే సర్వాణి రూపాణి విచిచ్చదీరః నామ ప్రజాయమానో నమో రుచాయ బ్రాహ్మయే రుచం బ్రాహ్మం జనేంతః తస్య దేవా సన్వసే శ్రీచపతనో అహో వ్యాత్తం ఇష్టం మనిషానా
भवं मनिषाना सर्वं मनिषाना शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मावादिशं प्रथमवादिशं सत्यमवादिशं तन्मावेत् यद्भक्तारमावेत् आवेन्माम् आवेत् भक्तारम् ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 पल्लवी पूर्वाचार्यामि भाज्यं परिकल्पयामि आचमनं परिकल्पयामि पात्र में अंकपाजी पात्र में पूर्वाचार्यस्तेनार्घ्यं परिकल्पयामि भाज्यं परिकल्पयामि आचमनं परिकल्पयामि स्नानवस्त्रधूपदीपादि सर्वोपचारान् समर्पयामि नैवेद्यं पंचमित्रमणे इन्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सज्जन्तवर्तेन परिसञ्जयामि मृतो वस्त्रणोसिः ॐ सबलवानाश्रुतेश्वरी गुणानि स्वामिने नमः फलं निवेदयामि कर्पूरं आरतयामि मंगलाय सर्वेषां श्रीलिंगेशाय मंगलम श्रीकांताय गानाय भेदेधनां देवेन्द्रनिवासाय श्रीनिवासाय मंगलम मंगलाशासनपरै मदाचार्य पुरोगमै सर्वैश्च पूर्वैराचार्यै सत्कृताय स्वमंगलम् ओम राजा रामचंद्र भगवान की ओम पवन सुत हनुमान की जय श्री राम ओम पश्चिमे वर्णकलशाय नमः उद्वासयिष्ये सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ भूमिर्भुवे देवी दिदेकमन्नादमन्नाध्यायादधे आयुङ्गो पृच्छुनरक्रमे शरणमातरं पुनः पितरञ्च प्रयञ्चुवः ऋगं शुद्धामविराजति वाक्पतङ्गाशिश्री प्रत्यश्चवहद्युभिः अस्य प्राणादमा अत्यन्तशिरजिरोजयत्तमपनस्थो धीपयामसि यत्तेवन्यप्रोक्तस्य पृथिवी मनतध्वसे आदित्या विश्वे तद्धेवा वसवश्च समाभरन् वेदने देवी वसुन्धरास्या वसुधा देवी वासवे ब्रह्मवर्चसा पितॄणां श्रोत्रञ्जये शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्ने व्यापिने सरस्वतीयः वायुमते जलसे दानासक्तं सोपरवेदने सोपरगङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रेषितीं देवीं नमामच्युतवल्लभाम् ॐ धनुर्धराय विद्महे सर्वसिद्धेः धीमहि तन्नो धरणी प्रचोदयात् नमो ब्रह्मणे नमो अस्मभ्ये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पते नमो विष्णवे बृहते करोमि सत्त्वा विदिशा प्रजामायुर्धनञ्च ॐ शान्तिः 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 उत्तरदिग्भागे कलशं वासयिष्ये मिडिल नियुक्तावश्यं पुरुषानहम् अश्वपूर्वां प्रथमद्यामस्य नादप्रबोधने श्रियं देवी उपह्वये धीर्मा देवी निषितां कांसोस्मितां हिरण्यं प्राकारां आर्द्रां जलन्तीं तृप्तां तर्पयन्तीं तस्मै स्थितां बद्धवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां वससां ज्वलन्तीं श्रियं लोके देवनिष्ठामुधारां तां तत्तने वेगं शरणमहं प्रबध्ये लक्ष्मीर्मे दशतां ताम्रणे आदित्यवर्णे तपसोत्कीर्तिमभ्यं ददातु मे शुक्तिभासामनां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अबोधिमसमर्थिञ्च सर्वां रत्नतमे गृहात् गन्धद्वारां द्वादशां उत्कृष्टां करीशरीं
ईश्वरेण सर्वभूतानां कामभूतमये श्रियं श्रीर्मे भयतो कशीमहि अशूनां रूपमन्नश्यमयि श्रीश्रियतां यशः आपसृजन्तु सिद्धानि निम्नीतवसने गृहे देवीं मातरं श्रियं वासयमे कुले आर्द्रां विष्णुकलां रत्नमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां नमावः जातवेदो लक्ष्मीमनभगामणे यस्यां हिरण्यं प्रबोधन्ता बोधाश्रोष्वान् इन्द्रियं पुरुषानहं पद्मप्रिये पद्मने पद्महस्ते पद्मालये पद्मदला इलाक्षी विश्वप्रिये विष्णुमनोनुमोदे तन्नो लक्ष्मी प्रचोदयात् सहना भवतु सहनो भुनक्तु नैवेद्यं भूर्भुवस्वः देवसत्यादिपृथिवी विष्णोर्बाहुभ्यां हस्ताभ्यां आददे फलनिवेदयामि कर्पूरमङ्गलनीराजनम् आरति सर्वतमय स्वामी वेंकटनिवासाय श्रीनिवासाय मंगलम मंगलम गोसलेन्द्राय महनीय गुणात्मने चक्रवर्तिनोजाय सार्वभौमाय मंगलम मंगलाशासनपदे पदाचार्य पुरोगमये सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मंगलम बोल राजा रामचंद्र भगवान की जय पवन सुत हनुमान की संदेहनानि वयस्सतीरतिराशानो अस्तु विवादेशां कृष्णपक्षयोरा शेषाना सहसोयामनोदाः इष्टम्भो दिवोदर्णः पृथिव्यामस्येषान सहसोयामनोदाः इष्टम्भो दिवोदर्णः पृथिव्यामस्येषान सहसोयामनोदाः महादेवी च विद्महे श्रीभूषक्त्यै च धीमहि तन्नो नीला प्रचोदयात् प्रत्यास्माहव्यै नमसोपसद्या मित्रं देवं मित्रदेयन्नो अस्तु अनुराधा अविशा वर्धयन्ता सुतङ्गेदेव शरदस्समीराः त्रीणि देवानां रुद्राणि त्रीणि चन्द्रागुंसि त्रीणि सवनानि त्रये इमे लोकाः विद्यामेव तद्वीर्या येषु लोकेषु प्रतिष्ठते हरिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः अग्निर्नः पान्ति कृत्तिकाः नक्षत्रं देवयम् इदमासां विचभूतनः यस्य भान्तिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः सकृतिकाभिः रविसंसानः अग्निर्नो देवसुविदे दधातु प्रजापते रोहिणी वेदपत्नी विश्वरूपा बृहते चित्रभानु सानो यज्ञस्य सुविदे दधातु यदा देवी शरदस्सवीराः रोहिणी देवी जगात्पुरस्तादु विश्वारूपाणि प्रतिबोधमान प्रजापतिकम् अविशा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमो राजा मगशीर्षेण आगन् शिवं नक्षत्रं प्रियमस्य धाम आप्यायमानो बहुधा जनेषु प्रेतप्रजां यजमाने दधातु यतोषीर्षमस्ति प्रियगं राजं प्रियतमं प्रियाणां तस्मै तु सोमाभिषादिदिक्षे उद्वासयिष्ये श्रेष्ठो देवानां प्रजागं ऋषिन्मोदवीरान् हेति रुद्रस्य पर्णो वृणक्तु आर्द्रा नक्षत्रं जशिताकं हविर्नः प्रपञ्चमानो दुरितान् विश्वा अभागशकं सन्नदतामनातिं पुनर्नो देवी दितिस्फुर्णोतु पुनर्वसूनः पुनरेतां यज्ञं पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः एवा नदेवी दितिरनर्वभिषामप्येतुपादः बृहस्पतिं प्रथमं जायमानः तिष्यं नक्षत्रम् अभिसम्भूव श्रेष्ठो देवानां प्रतनासु जिष्णुः दिशो न शर्मा अभियन्नो अस्तु तिष्यः परस्तादुतमद्यतो नः बृहस्पतिर्नः परिपातु पश्चात् पादेतां द्वेषो अभयं कृणुतां सुवीर्यस्य पते सुतम्
आश्वेशा एषा मनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षीयन्ति येन सर्पासु हवमागमिष्टाः दिवं देवी मनसञ्चरन्ति एषा माभ्यो मधुमध्यभूमि उभेनो नक्षत्रे हवमागताः स्वधाभिर्यं लोकं पितरं यागुंशामिन्मयागुं सदनप्रविद्मः मगासीज्ञगुं सुगतां जुषन्तां गवां पतुहीं फल्गुनीनामसित्वं तदर्यामन्वरुणमित्रचारु तन्त्वावयगं सनीतारकं सनीनां जीवाविन्दमुपसंविशेम ये नेमा विश्वा भुवनानि सन्ता यस्य देवानुसयन्ति चेतः हर्यमा राजाचरस्तु विस्मान् फल्गुनीना वशभोरोरवेति भवतु सहनो भुनक्तु सह वीर्यं करवावहै सर्वोपचारान् समर्पयामि फलं निवेदयामि ओम देवसत्य सुविध प्रशमे కూర్చోండి అమ్మా ఇంకా వాళ్ళకి కనిపించాలి అందరూ కూడా కూర్చోండి దయచేసి धन्यवाद पूर्णं दधाति मदिव्योसानिते कदा ब्रह्मणोपहारते कदैवा यमाना इत्ययो दधाति सम्राज्य विराजित्यादिप्रियानुगृहे लक्ष्मीनाष्टश्यामकेतयामानोषिकुम्भे जातते योगा विश्वं गुरुजं जगतुः बोल राजा रामचंद्र भगवान की बोल पवन सुत हनुमान की ओम वायुदिग्भागे कलशमुद्वासयिष्ये येन केवल नन्ददेवा हस्तानि धर्माणि प्रथमान्यासन्नो देहनाकं महिमानस्वतन्ते प्रपूर्वे साक्षात् देवाः ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजोभ्यं क्षत्रमजरकं सुवीर्यं गोमदस्युवदपसन्नदेह भगोः दाता भग इन्द्रदाता भगो देवी फल्गुनीराग्नेश भगस्येत्तम आयातु देवो सविता सवितोपयातु यज्ञयेन सूर्तार्धेन वहन् हस्तकं सुभगं विद्मनापसं प्रयच्छन्तं बपुरिं पुण्यमच्छा हस्तप्रयच्छात्वमृतुयमसीयः दक्षिणेन प्रतिगुरुप्रणेन एनतो धातारमद्या सविता विधेया यो नो हस्ताया प्रसुवादियज्ञं दष्टा नक्षत्रमभ्येति चित्रां शुभगं ससं युवजगं रोचमानां निवेशयन्नमुत्तमस्या गुच्छा रूपाणि विपुंसं भुवनानि विश्वा तन्नस्ता तदु चित्रा विचिष्टां तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्नक्षरोतु गोभिर्नो अश्वैशमनक्तु यज्ञं वायुर्नक्षत्रमप्येति निश्चां दिव्यागंसि ऋतुतामरातेः तन्नो वायु तन्नो देवासो न जानन्तु कामं तदिन्द्राग्निगृह्णां तद्दिशाके चित्राणामधिपत्निविशाके श्रेष्ठां ओम शांति शांति शांतिः ईशान्यदिग्भागे कलशम् उद्वासयिष्ये यज्ञैनैकमे यन्तदेवाः हस्तानि धर्माणि प्रथमान्यासन्देहनागमहिमानस्वतन्ते प्रपूर्वे साक्षात् देवाः तमेशानं जगतस्तु षष्पदिं भियं तन्मनसे होमहे भयं पूषानो इन्द्रो ज्येष्ठामनु नक्षत्रमेति यस्मिन् पत्रं वृत्ततूर्यो ततारा तस्मिन्मयम् अमृतं दुहानः क्षुदन्तरे मधुरितं दुरिष्टं पुरन्दराय वृषभाय विष्णवे आषाढाय सहमानाय मीदिषे इन्द्राय ज्येष्ठा मधुमद्दुहाना पुरं कृणोतु यजमानाय लोकम् मूलं प्रजां वीरवतीं विधेया पराचेत निर्मिति पराचा गोपिर्नक्षत्रं वशुभिः समक्तम् अहिर्भूया यजमानाय मह्यम् अहर्नो अद्य दुर्सुविते दधातु मूलं नक्षत्रमिति यद्वदन्ति पराचिं ताचं निर्मितिं दधामि शिवं प्रजायै शिवं प्रजयै शिवमस्तु मह्यम् या अन्तरिक्षपुतपार्थवीर्याः या सामाषाढा अनियन्त्रिकामं याः याश्च वैशक्तोरितप्रासचीर्याः या सा मषाढा मधुमक्षयन्ते तदाश अपशयन्तु शक्यं तन्नक्षत्रं प्रदतां पशुभ्यः ऋषिर्विष्णुर्यैः विश्वान् देवान् अविशा वर्धयन्ति परिसवर्णाय नमः उद्वासयिष्ये
कृतमाज्ञासन्देशनाकं महिमानस्वदन्ते त्रमूर्ते साध्यासन्ति देवाः विश्वान् देवानविषा वर्धयन्ति आषाढाकामा उपयातु यज्ञम् उपश्रुणोमि वाचं महीं देवी विष्णुपत्नी मधुर्यां प्रतीचैमे नागमुडैत्रिश्यव इच्छमाना पुण्यग्विश्लोकं विजमा दक्षिणतो अभियन्तु शर्विष्ठा पुण्यं नक्षत्रम् अभिसंविशा यज्ञन्नो राजा वरुणा उपयातु तन्नो विश्वे अभिषयन्तु देवा तन्विश्वा भूतानि प्रतिमोदमाना देवा प्रसवप्येन्ति सर्वे गोष्ठपदासो मृतस्य गोपा विप्राजमाना सवितस्तना उग्रा अंतरिक्षं परोहत तद्या सकं सूर्या देवमजमेकपादं गोष्ठपदासो अनियन्ति सर्वे ज्येष्ठो देवानां उतमानुषाणां तं ब्राह्मणा सोमये पुत्रियं परिषद्य कुस्तुवन्तः अहितुं रक्षन्ते नमसोपसद्य पूषारे वच्यस्वेति पन्तां पुष्टपति पशुपा वाचपश्चौ इमानि हव्या प्रेताजुषाण सुगैर्नो यानुपेतां यज्ञं शुक्रान् कशून् रक्षतु देवतीनः गावो नो अश्वाकम् अन्वेति पूषा अन्नकं रक्षन्तो बहुधा रूपं वाचकं सन्तां यजमानाय यज्ञम् ॐ शान्तिः तदश्विनाश्वयोपयता शुभङ्गपुष्टौ स्वयमेपरिश्वैः स्वनक्षत्रकम् अविशाजन्तौ उद्वासं पृक्तौ दिशा समुक्तौ यौ देवानां दिशजौ हव्यवाहौ विश्वस्य दूता अमृतस्य गोपौ तौ नक्षत्रं जुजुषानोपेतां नमो अश्विभ्यां नमो अश्वयुग्माभ्याम् उपपात्मानं भरणीर्भरन्तु सत्यमो राजा भगवान् विशिष्टा लोकस्य राजा महतो महान् हि सुगन्नः पन्तामभयां कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेन अप्यसिञ्च देवा तदस्य चित्रकम् अविशाजाम उपपात्मानं भरणीर्भरन्तु ॐ शान्तिः पूर्वाचार्यस्तेन अर्घ्यं परिकल्पयामि आज्यं परिकल्पयामि आचमनं परिकल्पयामि प्राणवस्त्रधूपदीपादि सर्वोपचारां समर्पयामि धन्यवादमुदो पूर्णं ददाति मति दोषानि देकदा ब्रह्मणपहारते देव यमना इष्टेषु दधाति मङ्गलाशासनपरे तदाचार्य पुरोगमयि सर्वैश्च पूर्वैराचार्यै सत्कुलायास्तु मङ्गलम् बोल राजा रामचंद्र भगवान की बोल पवन सुत हनुमान की